श्रीवत्साभ्यां नमः श्रीवृंदराभ्यां नमः अरविष्ठाभ्यां नमः श्रीरामाभ्यां नमः सर्वेभ्यो महादेवेभ्यो वेदेभ्यो नमो नमः आदौ दीपाराधनं कृत्वा ओम जीवस्वरूप परमात्मने नमः तं पृथक्यात्मने गन्धं परिकल्पयामि हम आकाशात्मने विष्णुं परिकल्पयामि यं वायुतत्त्वात्मने भूतं परिकल्पयामि तं तेजस्तत्त्वात्मने तेजं परिकल्पयामि हम अमृतत्वात्मने अमृतोपहारनैवेद्यं परिकल्पयामि जीवस्वरूप परमात्मने नमः तं सर्वतत्त्वात्मने ताम्बूलादि सर्वोपचारार्थे प्रार्थनापूर्वक नमस्कारान् समर्पयामि आसम्य प्राणानायज्ञ नेत्रो आसम्य नेत्रो आसम्य ओम केशवाय नमः ओम नारायणाय नमः ओम माधवाय नमः ओम कृष्णाय नमः ओम कृष्णाय नमः पावनाय नमः श्रीराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकीर्तनाय नमः वासुदेवाय नमः मृत्युंजयाय नमः नरसिंहाय नमः प्रजोत्तमाय नमः मधोक्षजाय नमः ज्ञानसिंहाय नमः उच्चिताय नमः जनार्दनाय नमः वेदाय नमः हरे नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमो नमः उत्तिष्ठन्तु चंद्रवासन जोसे मी आवड पक्क నుంచి వెనక్కివే उत्तिष्ठन्तु भूतविशाखाः एते भूमिभारगाः एते जातरोधः ब्रह्मण वदमारभे देवी गायत्री छन्दः प्राणायामे विनियोगः मुख पట్టుకొని ప్రాణాయామం చేయి ओम भूः ओम भुवः ओम भुवः ओम महः ओम नः ओम नमः ओम सत्यं अंगद्याग्नेन अभ्याग्रे सम्मेत्यं पावनाजनं प्राणायामं प्रोक्तं नशेभ्यं प्रगल्भितं ओम आपोज्यो देवसोमृतं ब्रह्मभोर्भवस्वरो मम अनुको यजमानस्य वाक्य समस्त दक्षिणकाल श्री परमेश्वर प्रतिष्ठ श्री परमेश्वर प्रीत्यर्थं शुभाभ्यां शुभेशोभमंगले मुहूर्ते प्रभुज्ञ जम्बोद्यमे भारत प्रदेशे खंडे में और दक्षिण दिग्भागे श्री वायुव्य प्रदेशे कृष्णा गोदावरी और मध्य देशे त्रिशक्ति देवालये समस्त देवता ब्राह्मण हरिहर गुरुजन दक्षिणायने वर्जनो श्रावण मासे शुक्लपक्षे प्रतिपद्यां वासरे भृगुवासरे शुभवासरे शुभनक्षत्रे शुभयोगे शुभकरण एवं जयेन्द्रजयितायां शुभदमानयोगिनेजमानस्य श्रीमान् श्रीमतः गंगाधरगोत्रोद्भवस्य यादगिरीनामधेस्यास्य समवत्याः सर्वदानाम्याः एनां ज्येष्ठकुमारः कृष्णानामधेस्यास्य धर्मवत्याः स्वातीनाम्याः लीलासाई नामधेस्य नीलकण्ठसाई नामधेस्य कनिष्ठकुमारः अशोक नामधेस्य धर्मपत्न्याः श्रीवाणी नाम्याः साई तेजस्वी नाम्याः साई लीला नाम्याः साई रुद्रनाथ नामधेस्य सहकुटुम्बस्य सुपरिवारस्य आयुष्याभिवृद्ध्यर्थम् गंगाधर गोत्रोद्भवस्य देवराज नामधेस्य राधा नाम्याः कावेरी नाम्याः बन्नी नामधेस्य सहकुटुम्बस्य सुपरिवारस्य आयुष्याभिवृद्ध्यर्थं మీ ఇక్కడ ఉన్న వాళ్ళందరూ కూడా చేతులు జోడించి మనసులో మీ గోత్రాలు మీ ఇంట్లో ఉన్న వాళ్ళందరి పేర్లు కూడా చెప్పుకోండి మనసులో నానా గోత్రోద్భవస్య నానా నామధేస్య సహకుటుంబస్య సుపరివారస్య ఆయుష్యాభివృద్ధ్యర్థం నమస్కారం చేస్తూ చెప్పండి అస్మాకం మమ సహ కుటుంబాన యోగ క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్య ऐश्वर्य अभिवृद्ध्यर्थं धर्म अर्थ काम्य मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं मम चिंतित मनोरथ अभीष्ट फल सिद्ध्यर्थं संकल्पित श्री रेणुका एल्लम्म देवता परिपूर्ण अनुग्रह प्रसादेन मम निवसित गृहेषु धनकनक वस्तुवाहन धेनुकांचन पुत्रपौत्र वंशगोत्र अभिवृद्धि अर्थं मम कुमारस्य कुमार्याः वाक्स्थाने ज्ञान सरस्वती अनुग्रह प्रसादेन सकल विद्या पारंगत सिद्ध्यर्थं मम उन्नत उद्योग अधिकार योग्यता सिद्ध्यर्थं